श्रीमद्भागवत महापुराणम पंचदशोध्याय प्रथम स्कंध। परीक्षित को राज्य प्रदान पूर्वक कृष्ण विरह व्यथित पांडव मानकर स्वर्गारोहण। सुत उवाच एवं कृष्ण सखः कृष्णो भ्राता राज्ञा विकल्पित नाना शंकास्पदं रूपं कृष्ण विश्लेषकर्षित शोकेन शुष्यद्वदन हृत्सरोज हतप्रभ विभुं तमेवानुध्यायन् नाशक्नोत् प्रतिभासितुम्। कृष्णेन संस्तब्धसुतः पाणिनामभ्युजो नेत्रयोः परोक्षेण समुन्नद्ध प्रणयोत्कण्ठकातरः सख्यं मैत्रीं सौहृदं च सारथ्यादिषु संस्मरन् नृपम् अग्रजमित्याह बाष्पगद्गदया गिरा। अर्जुन उवाच वञ्चितोऽहं महाराज हरिणा बन्धुरूपिणा येन मे अपहृतं तेजो देव विस्मापनं महत् यस्य क्षणवियोगेन लोके ह्यप्रियदर्शन उत्खेन रहितो ह्येष मृतकः प्रच्यते यथा यत्संश्रयाद्रुपदगेहम् उपागतानां राज्ञां स्वयंवरमुखे स्मरद्दुर्मदानां तेजोहृतं खलु मयाभिहतश्च मत्स्यः सज्जीकृतेन धनुषाधिगता च कृष्णा यत्सन्निधावहमु खाण्डवमग्नयेदाम् इन्द्रं च सामरगणं तरसा विजित्य लब्धा सभामयोक्कृताद्भुतकल्पमाया दिग्भ्योऽन्नहरन्नृपतयो बलिं मध्वरेते यत्तेजसा नृपशिरोऽग्रे महन्मखार्थे अर्जुनोजस्तव गजायत सप्तवीर्यः तेन हृतः प्रमथनो नाथ खमकाय भूपा जन्मोचितोस्तनयन् बलिमध्वरेते यत्तेजसा नृपशिरोऽघ्रिं महन्मखार्थे अर्जुनोजस्तव गजायत सप्तवीर्यः तेन हृतः प्रमथनाथमखाय भूपा जन्मोचितास्तनयन् बलिमध्वरेते पत्न्यास्तवाधीम् अकक्लिपमहाभिषेक श्लाघिष्टचारु कवरं कितवेशवायम् स्पृष्टविकीर्जं पदयो पतिताश्रीमुख्या जस्तश्रियो कृतहते सविमुक्तकेशा यो न जुगोपवनमेत्य दुरन्तपृष्ठात् दुर्वासशौरे विहितात् अयुताग्रभूगुप्स साकान्नमिष्टम् उपयुज्य चतस्त्रिलोकीं तृप्ताममस्तसलिले विनिमग्नसङ्घः यत्तेजसाथ भगवान् युधिशूलपाणिर्विस्मापितः सगिरिजोत्सस्त्रमदानिज्यमे अन्येऽपि चाहम् अमूनैव कळेवरेण प्राप्तो महेन्द्रभवने महदासनार्थम् तत्रैव मे विहरतो भुजदण्डयुग्मं गाण्डीवलक्षणम् अरातिविधाय देवः सेन्द्राश्रिता यदनुभावितमादमीढ तेनाहमद्यं मुषितः पुरुषेण भुम्ना यद्बान्धव कुरुबलाब्धिमनन्तपार एको रथेन ततरेऽहम् अतार्यसक्तम् प्रत्याहृतं बहुधनं च मया परेषां तेजास्पदं मणिमयं च हृतं शिरोभ्यः यो भीष्मकर्णगुरुशल्य चमुष्वद्रभ्र राजन्यवर्जरथमण्डलमण्डितासु अग्रे चोरो मम विभो रसजूथपाना मायुर्मनांसि च दृशा सह ओजार्चात् यद्वश्मा प्रणिहितं गुरुभीष्मकर्ण न स्फूर्ति गर्तशैलमन्दवबाल्लिकाद्यै
अस्त्राण्यमोघ महिमानि निरूपितानि नोपस्पृष्टुहरिदासमिमासुराणि सौत्ये वृतः कुमतिनात्मदईश्वरा मे जत्पादपद्ममभाय भजन्ति भव्या मां सन्तवाहं मरयो रथेन भुविष्टं न प्राहरन् जदनुभावः निरस्तिचित्ता नर्माण्योदाररुचिरस्मितशोभितानि हे पार्थ हे अर्जुन सखे कुरु नन्दनेति सञ्जल्पितानि नरदेव हृदि स्पृशानि स्मर्तुर्लुठन्ति हृदयं मम माधवस्य सज्जासनाटनविकर्थन भोजनाधि स्वक्याद्वयस्य ऋतवानिति विप्रलब्ध सख्युः सखेव पितृवतन्नय सर्वं सेहे महान्मतियो महान्महतियो कुमते तरङ्गं मे सोऽहं नृपेन्द्ररहित पुरुषोत्तमेन सख्या प्रियेण सुहृदा हृदयेन शून्यः अध्यन्नुरुक्रम अपरिग्रहमङ्गरक्षन् गोपैर सद्भिरविनिर्जितोऽस्मि तद्वै धनुस्त्वयिषवः सरोथो हयास्ते सोऽहं रथी नृपतयो जता नमन्ति सर्वं क्षणेन तदभूत सदीसरिक्तं भस्मन् हुतं कुहकराद्धम् इवोक्तमुष्याम् राजंस्तयाभिपृष्टानां सुहृदां सुहृत्पुरे विप्रशाप विमूढानां निघ्नतां मुष्टिभिर्मिथा वारुणीं मदिरां पीत्वा मदोन्मथितचेतसाम् अजानतामिवान्योन्यं चतुःपञ्चावशेषितः प्रायेणैतद्भगवत ईश्वरस्य विचेष्टितं मिथो निघ्नन्ति बुधा भूतानि भावयन्ति च जन्मिथा जलोकसां दले जन्मन्महान्तो तद्युङ्किणय दुर्बलान् बलिनो राजन् महान्तो बलिनो मितः एवं बलिष्ठैर्जदुभिर्महद्भिर्ततान्विभुः जदुन् जदुभिरेन्योन्यं भूभाराणां संहार देशकालार्थयुक्तानि हृत्तापपोषमानि च हरन्ति स्मरतश्चित्तं गोविन्दाभिहितानि मे सुत उवाच एवं चिन्तयतो जिष्णो कृष्णपादसरोरुहं सौहार्देनातिगाढेन सन्तासीत् विमला मतिः वासुदेवाङ्घ्यनुध्यानं परिबृंहितरं हसा भक्त्या निर्मितिथाशेष कषायधि शृणोर्जुनः गीतं भागवतां ज्ञानं यत्तत्सङ्ग्राममूर्धनि कालकर्मतमोरुद्धं पुनरध्यगमद्विभुः विशोकब्रह्मसम्पत्त्या सञ्छिन्नद्वैतसंशय लीनप्रकृतिनैर्गुण्यात् लिङ्गलिङ्गदात्वादासम्भवः निशम्य भगवन्मार्गं संस्थां जदुकुलस्य स्वपथाय मतिचक्रे निर्भूतात्मा युधिष्ठिरः निशम्य भगवान् मार्गं संस्थां जदुकुलस्य सः पाथाय मतिं चक्रे निभृतात्मा युधिष्ठिरः पृथाप्यनुसृत धनञ्जयोजितं नाशं जदुना भगवद्गतिं च चाताम् एकान्तभक्त्या भगवत् अत्यधोक्ष्यजे निवेशितात्मो पररामसंस्कृते जया हरद्भुवो भारं तां तनुं विजहावजः कण्टकं कण्टकेनेव द्वयं चापि सितुः समम् यथा मत्स्यादिरूपाणि धत्ते जह्याद्यथा नट भूभार क्षपितो येन जहोतच्च कळेवरम् यदा मुकुन्द भगवान् इमां महिं जहो स्वतन्वा श्रवणीय सत्कथः तदा हरे वा प्रतिबुद्धचेतसा मधर्महेतु
परिरत्नवर्तत युधिष्ठिर तत्सत्परिसर्पणं बुधः पूरे च राष्ट्रे च गृहे तथात्मनि विभाव्य लोभान्वितजिह्वसंहिंसनां दधर्मचक्रं गमनाय पर्यदात् स्वराट् पौत्रं विनयनमात्मनः सुषमं गुणैः तोयोनिव्यापतिं भूमेरभ्यसिञ्चद्गजाह्वये मथुरायां तथा वज्रं शूरसेनापतिं ततः प्राजापत्यां निरूप्यस्तिम् अग्निपीपवधीश्वरः विसृज्य तत्र तत्सर्वं दुकुलवलयादिकं निर्ममो निरहङ्कारः सञ्छिन्नाशेषभङ्गनः वाचं जुहाव मनसि तत्प्राणो इतरे शतं मृत्यावपानं सोत्सर्गं तं पञ्चत्वे यजो हवेत् त्रित्वे हुत्वा स पञ्चत्वं तच्चैकत्वे जुहन्मिनि सर्वम् आत्मन्यो जुहोवित् ब्रह्मण्यात्मं नमभयेत् चिरवासा निराहारो बद्भङ्गमुक्तमूर्धजः दर्शयन्नात्मनो रूपं जडोन्मत्तपिशाचवत् अनपेक्षमाणो निरगादशृण्वन् बधिरो उदीचिं प्रविवेशासां गतपूर्वां महात्मभिः हृदि ब्रह्मपरं ध्यायन् न वर्तेत यतो गतः सर्वे तमनुनिर्जग्रु भ्रातारः कृतनिश्चया कलिना धर्ममित्रेण दृष्ट्वा सृष्टा प्रजा भुवि ते साधु कृतसर्वार्था ज्ञात्वा वत्न्तिकमात्मनः मनसा धारयामासु वैकुण्ठचरणाम्बुजम् तद्ध्यानोद्रिक्तया भव्या भक्त्या विशुद्धधिषणा परे तस्मिन् नारायणपदे एकान्तमतयो गतिम् तद्ध्यानेद्रिक्तया भक्त्या विशुद्धधिषणा परे तस्मिन् नारायणपदे एकान्तमतयो गतिम् अवापुर्दूरवापां ते असद्भिर्विषयात्मभिः विद्युतकल्मषास्थानं विरजेनात्मनैव हि विदुरोऽपि परित्यज्य प्रभासे देहमात्मवान् कृष्णावेशेन तच्चित्तः पितृभिः स्वक्षयं जयो द्रौपदी च तदाज्ञाया पतिनामनपेक्षतां वासुदेवे भगवती एकान्तं मतिरापतं यः श्रद्धयेतत् भगवत्प्रियाणां पाण्डवसुतानां च सम्प्रयाणं शृणोत्यलं स्वस्थयनं पवित्रं लब्ध्वा हरिभक्तिमुपैति सिद्धिम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे पाण्डवस्वर्गारोहणनाम पञ्चोदशाध्यायः। भीमस्यापि ऋणे भङ्गो मुने अपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोषो न विद्यते मम दोषो न विद्यते मम दोषो न विद्यते।